श्रीगुरुभ्यो नमः। हरिः ओम्। ब्रह्मान्ता गुरवः साक्षादिष्टं दैवं श्रियः पतिः। आचार्या श्रीमदाचार्याः सन्तु मे जन्म जन्मनि। पूर्णप्रज्ञकृतं भाष्यमादौ तद्भावपूर्वकम् यो व्याकरोन्नमस्तस्मै पद्मनाभाख्ययोगिने। स सीतामूलरामार्चा कोशे गजपते स्थिता। येनानीता नमस्तस्मै श्रीमन्नृहरिभिक्षवे। साधिताखिलसत्तत्त्वं बाधिताखिलदुर्मतम् बोधिताखिलसन्मार्गं माधवाख्ययतिं भजे। यो विद्यारण्यविपिनं तत्त्वमस्यसिनाच्छिनत् श्रीमदक्षोभ्यतीर्थार्यहंसेनं तं नमाम्यहम्। यस्य वाक्कामधेनुर्नः कामितार्थान् प्रयच्छति सेवेतं जययोगीन्द्रं कामबाणच्छिदं सदा। माद्यदद्वैत्यन्धकारप्रद्योतनमहर्निशम् विद्याधिराजं सुगुरुं ध्यायामि करुणाकरम्। वीन्द्रारूढपदासक्तं राजेन्द्रमुनिसेवितं श्रीकवीन्द्रमुनिं वन्दे भजतां चन्द्रसन्निभम्। वासुदेवपदद्वन्द्ववारिदासक्तमानसम् पदव्याख्यानकुशलं वागीशयतिमाश्रये। द्युमण्यभिजनाब्जेन्दो रामव्यासपदार्चकः रामचन्द्रगुरुर्भूयात् कामितार्थप्रदायकः। यद्भक्त्या मूलरामस्य पेटिका त्यक्तभूमिका विद्यानिधिर्धियं दद्यादष्टषष्ट्यब्दपूजकः। रघुनाथगुरुं नौमि विद्यानिधिकरोद्भवम्। कूर्मो वरुणगङ्गे च यस्य प्रत्यक्षतां गताः महाप्रवाहिनी भीमा यस्य मार्गमदान्मुदा। रघुवर्यो मुदं दद्यात् कामितार्थप्रदायकः। भावबोधकृतं सेवे रघूत्तममहागुरुम्। यच्छिष्यशिष्यशिष्याद्याष्टिप्पण्याचार्यसंज्ञिताः न दग्धं यस्य कौपेनमग्नौ दत्तमपि स्फुटम्। वेदव्यासगुरुं नौमि श्रीवेदेशनमस्कृतम्। श्रीमत्सुधाद्भुताम्बोधिविक्रीडनविचक्षणान् वाक्यार्थचन्द्रिकाकारान् विद्याधीशगुरून् भजे। विद्याधीशाब्धिसम्भूतो विद्वत्कुमुदबान्धवः वेदनिध्याख्यचन्द्रोऽयं कामितार्थान् प्रयच्छतु। वेदनिध्यालवालोत्थो विदुषां चिन्तितप्रदः सत्यव्रताख्यकल्पद्रुर्भूयादिष्टार्थसिद्धये। अनधीत्य महाभाष्यं व्याख्यातं यदनुग्रहात् वन्दे तं विधिना सत्यनिधिं सज्ञानसिद्धये। सत्यनाथगुरुः पातु यो धीरो नवचन्द्रिकाम् नवामृतगदातीर्थताण्डवानिव्यचीकृपत्। सत्यनाथाब्धिसम्भूतः सद्गो गणविजृम्भितः सत्याभिनवतीर्थेन्दुः सन्तापान् हन्तु सन्ततम्। सत्याभिनवदुग्धाब्धेः सञ्जातः सकलेष्टदः श्रीसत्यपूर्णतीर्थेन्दुः सन्तापान् हन्तु सन्ततम्। सत्यपूर्णाम्बुधेर्जातो विद्वज्जनविजृम्भितः दनीध्वंसेतु नस्तापं श्रीसत्यविजयोडुपः। श्रीसत्यविजयाम्बोधेर्जातं सत्यप्रियामृतम्। जरामृते जङ्घने तु विबुधानां मुदे सदा। नैवेद्यगविषं रामे वीक्ष्य तद्भुक्तिभाग्गुरुः। यो दर्शयद्रविं रात्रौ सत्यबोधोऽस्तु मे मुदे। विष्णोः पदश्रिद्गोव्रातैः स्वान्तध्वान्तनिवारकः। श्रीसत्यसन्धसूर्योऽयं भासतां नो हृदम्बरे। श्रीसत्यसन्धसिन्धूत्थः श्रीसत्यवरचन्द्रमाः। प्रार्थितार्थप्रदो नित्यं भूयः स्यादिष्टसिद्धये। श्रीसत्यवरदुग्धाब्धेरुत्थिता जगतीतले। सुधा श्रीसत्यधर्माख्या पावयेत् स्मरतः सतः। सत्यधर्माब्धिसम्भूतश्चिन्तामणिविजृम्भितः। सत्यसङ्कल्पकल्पद्रुः कल्पयेत् कामधुं मम। सत्यसङ्कल्पवार्ध्युत्थः सत्यसन्तुष्टचन्द्रमाः। प्रार्थिताशेषदाता च भक्तवृन्दस्य नित्यदा। सत्यसन्तुष्टदुग्धाब्धेर्जातः सत्यपरायणः। चिन्तामणिः सदा भूयात् सतां चिन्तितसिद्धये। सत्परायणदुग्धाब्धेः सञ्जाता कीर्तिकामदा। कामधेनुः सत्यकामनाम्नी भूयात् सतां मुदे। सत्यकामार्णवोद्भूतः श्रीमत्सत्येष्टसद्गुरुः। सतां चिन्तामणिरिव चिन्तितार्थप्रदो भुवे। सत्येष्टार्यसरिन्नाथादुद्भूतोद्भुतदर्शनः। नाशयेद्धृदयध्वान्तं सत्पराक्रमकौस्तुभः। सत्पराक्रमदुग्धाब्धेः सञ्जातः कीर्तिचन्द्रिकः। सन्तापं हरतु श्रीमान् सत्यवीरेन्दुरञ्जसा। सत्यवीरालवालोत्थो विदुषां चिन्तितप्रदः। सत्यधीराख्यकल्पद्रुर्भूयादिष्टार्थसिद्धये। सत्यधीरकराब्जोत्थो ज्ञानवैराग्यसागरः। सत्यज्ञानाख्यतरणिः स्वान्तध्वान्तं निकृन्ततु। आसेतोरातुषाराद्रेर्यो दिशो जितवान्मुहुः। सत्यध्यानगुरुः पातु यतीन्द्रैरपि पूजितः। प्रावोचद्योऽधिकं न्यायसुधावाक्यार्थचन्द्रिकाम्। सत्यप्रज्ञगुरुर्दद्यात् प्रज्ञां वैदान्तिकीं सदा। वेङ्कटेशाद्रिमारभ्य सेतुं तोताद्रिपूर्वकान्। गत्वा दिग्विजये पातु सत्याभिज्ञगुरुत्तमः। सत्याभिज्ञकराब्जोत्थान् 50 वर्षपूजकान् सत्यप्रमोदतीर्थार्यान् नौमि न्यायसुधारतान्। श्री श्री सत्यात्मतीर्थ गुरु महाराज की। श्रीकृष्णार्पणमस्तु।